ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. త్రయోదశోऽధ్యాయः 13th చాప్టర్ దుర్గా సప్తశతి. ऋषिरुवाच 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 एतत्ते कथितं भूप एतत्ते कथितं भूप एतत्ते कथितं भूप एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् देवी माहात्म्यमुत्तमम् देवी माहात्म्यमुत्तमम् देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी एवं प्रभावा सा देवी एवं प्रभावा सा देवी एवं प्रभावा सा देवी ययेदं धार्यते जगत् ययेदं धार्यते जगत् ययेदं धार्यते जगत् ययेदं धार्यते जगत् विद्या तथैव क्रियते विद्या तथैव क्रियते विद्या तथैव क्रियते विद्या तथैव क्रियते भगवद्विष्णुमायया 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 तया त्वमेष वैश्यश्च तया त्वमेष वैश्यश्च तया त्वमेष वैश्यश्च तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः तथैवान्ये विवेकिनः तथैवान्ये विवेकिनः तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोह्यन्ते मोहिताश्चैव मोह्यन्ते मोहिताश्चैव मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे मोहमेष्यन्ति चापरे मोहमेष्यन्ति चापरे मोहमेष्यन्ति चापरे तामुपैहि महाराज तामुपैहि महाराज तामुपैहि महाराज तामुपैहि महाराज शरणं परमेश्वरीम् शरणं परमेश्वरीं शरणं परमेश्वरीं शरणं परमेश्वरीम् आराधिता सैव नृणाम् आराधिता सैव नृणाम् आराधिता सैव नृणाम् आराधिता सैव नृणाम् भोगस्वर्गापवर्गदा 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 मार्कण्डेय उवाच मार्कण्डेय उवाच मार्कण्डेय उवाच मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा इति तस्य वचः श्रुत्वा इति तस्य वचः श्रुत्वा इति तस्य वचः श्रुत्वा सुरतः स नराधिपः सुरथः सरनाधिपः सुरथः सरनाधिपः नराधिपः सुरथः स नराधिपः सुरथः स नराधिपः सुरथः स नराधिपः प्रणिपत्य महाभागम् प्रणिपत्य महाभागम् प्रणिपत्य महाभागम् प्रणिपत्य महाभागम् तमृषिं संशितव्रतम् तमृषिं संसितव्रतम् तमृषिं संसितव्रतम्
तं शंसितव्रतम् निर्विण्णोति ममत्वेन निर्विण्णोति ममत्वेन निर्विण्णोति ममत्वेन निर्विण्णोति ममत्वेन राज्यापहरणेन च राज्यापहरणेन च राज्यापहरणेन च राज्यापहरणेन च जगाम सद्यस्तपसे जगाम सद्यस्तपसे जगाम सद्यस्तपसे जगाम सद्यस्तपसे स च वैश्यो महामुने स च वैश्यो महामुने स च वैश्यो महामुने स च वैश्यो महामुने सन्दर्शनार्थमम्बाया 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 नदीपुलिनमास्थितः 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 स च वैश्यस्तपस्तेपे स च वैश्यस्तपस्तेपे स च वैश्यस्तपस्तेपे स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् देवी सूक्तं परं जपन् देवी सूक्तं परं जपन् देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः तौ तस्मिन् पुलिने देव्याक् तौ तस्मिन् पुलिने देव्याक् तौ तस्मिन् पुलिने देव्याक् कृत्वा मूर्तिं महीमयीम् कृत्वा मूर्तिं महीमयीम् कृत्वा मूर्तिं महीमयीम् कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्याः अर्हणां चक्रतुस्तस्याः अर्हणां चक्रतुस्तस्याः अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः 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 निराहारौ यतात्मानौ निराहारौ यथात्मानौ निराहारौ यथात्मानौ निराहारौ यथात्मानौ तन्मनस्कौ समाहितौ तन्मनस्कौ समाहितौ तन्मनस्कौ समाहितौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव ददतुस्तौ बलिं चैव ददतुस्तौ बलिं चैव ददतुस्तौ बलिं चैव निजगात्रासृघुक्षितम् निजगात्रासृगुक्षितम् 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 एवं समाराधयतोस् एवं समाराधयतोस् एवं समाराधयतोस् एवं समाराधयतोस् त्रिभिर्वर्षैर्यतात्मनोः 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 परितुष्टा जगद्धात्री परितुष्टा जगद्धात्री परितुष्टा जगद्धात्री परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका प्रत्यक्षं प्राह चण्डिका प्रत्यक्षं प्राह चण्डिका
प्रत्यक्षं प्राह चण्डिका देव्युवाच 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 यत्प्रार्थ्यते त्वया भूप यत्प्रार्थ्यते त्वया भूप यत्प्रार्थ्यते त्वया भूप यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन त्वया च कुलनन्दन त्वया च कुलनन्दन त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वम् मत्तस्तत्प्राप्यतां सर्वं मत्तस्तत्प्राप्यतां सर्वं मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि ते परितुष्टा ददामि ते परितुष्टा ददामि ते परितुष्टा ददामि ते मार्कण्डेय उवाच मार्कण्डेय उवाच मार्कण्डेय उवाच मार्कण्डेय उवाच ततो वव्रे नृपो राज्यम् ततो वव्रे नृपो राज्यम् ततो वव्रे नृपो राज्यम् ततो वव्रे नृपो राज्यम् अविभ्रंश्यन्यजन्मनि अबिभ्रंश्यन्यजन्मनि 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 अत्रैव च निजं राज्यम् अत्रैव च निजं राज्यम् अत्रैव च निजं राज्यम् अत्रैव च निजं राज्यम् हतशत्रुबलं बलात् हतशत्रुबलं बलात् हतशत्रुबलं बलात् हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानम् सोऽपि वैश्यस्ततो ज्ञानम् सोऽपि वैश्यस्ततो ज्ञानम् सोऽपि वैश्यस्ततो ज्ञानम् वव्रे निर्विण्णमानसः वव्रे निर्विण्णमानसः वव्रे निर्विण्णमानसः वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञस् ममेत्यहमिति प्राज्ञस् ममेत्यहमिति प्राज्ञस् ममेत्यहमिति प्राज्ञस् सङ्गविच्युतिकारकम् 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 देव्युवाच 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 स्वल्पैरहोभिर्नृपते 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 स्वं राज्यं प्राप्स्यते भवान् स्वं राज्यं प्राप्स्यते भवान् स्वं राज्यं प्राप्स्यते भवान् स्वराज्यं प्राप्स्यते भवान् हत्वा रिपूनः स्खलितम् हत्वा रिपूनस्खलितम् हत्वा रिपूनस्खलितम् हत्वा रिपूनस्खलितम् तव तत्र भविष्यति तव तत्र भविष्यति तव तत्र भविष्यति तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य मृतश्च भूयः सम्प्राप्य मृतश्च भूयः सम्प्राप्य मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः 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 सावर्णिको मनुर्नाम सावर्णिको मनुर्नाम सावर्णिको मनुर्नाम सावर्णिको मनुर्नाम भवान् भुवि भविष्यति भवान् भवि भविष्यति
भवान् भवि भविष्यति भवान् भवि भविष्यति वैश्यवर्यत्वया यश्च वैश्यवर्यत्वया यश्च वैश्यवर्यत्वया यश्च वैश्यवर्यत्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः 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 सम्प्रयच्छामि संसिद्ध्यै तं प्रयच्छामि संसिद्ध्यै त्वं प्रयच्छामि संसिद्ध्यै तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति तव ज्ञानं भविष्यति तव ज्ञानं भविष्यति तव ज्ञानं भविष्यति मार्कण्डेय उवाच मार्कण्डेय उवाच मार्कण्डेय उवाच मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी इति दत्त्वा तयोर्देवी इति दत्त्वा तयोर्देवी इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् यथाभिलषितं वरम् यथाभिलषितं वरम् यथाभिलषितं वरम् बभूवान्तर्हिता सद्यो बभूवान्तर्हिता सद्यो बभूवान्तर्हिता सद्यो बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता भक्त्या ताभ्यामभिष्टुता भक्त्या ताभ्यामभिष्टुता भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा एवं देव्या वरं लब्ध्वा एवं देव्या वरं लब्ध्वा एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियऋषभः सुरथः क्षत्रियर्षभः सुरथः क्षत्रियर्षभः सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सूर्याज्जन्म समासाद्य सूर्याज्जन्म समासाद्य सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः सावर्णिर्भविता मनुः सावर्णिर्भविता मनुः सावर्णिर्भविता मनुः. So last two shlokas will get repeated again. So we will do as full sentences for this last two again. Iti dattva tayordevi yathaభిलषितं varam. इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता. एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियऋषभः एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ॐ सूर्याज्जन्म समासाद्य
सावर्णिर्भविता मनुः क्लीं ॐ सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ॐ सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ॐ ॐ श्रीजगदम्बार्पणमस्तु। ॐ श्रीजगदम्बार्पणमस्तु। ॐ श्रीजगदम्बार्पणमस्तु। ॐ श्रीजगदम्बार्पणमस्तु।